स्वतंत्रता दिवसस्य 75तमवर्षग्रन्थेः अवसरे स्वतन्त्रतायाः अमृत महोत्सवस्य अन्तर्गतं विभिन्न आयोजनानाम् औपचारिकः शुभारम्भः। राष्ट्रपतिः रामनाथ कोविन्दः स्वतन्त्रता दिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रं सम्बोधयिष्यति। जनसहभागितायाः भावनायाः अन्तर्गतं स्वाधीनतायाः अमृत महोत्सवं दूरदर्शनम् आकाशवाणी च अपि मानयतः स्वतन्त्रता दिवसे पूर्णदिने विशेषप्रसारणं करिष्यतः। कोरोना संक्रमणं विरुध्य सूच्यौषधौ वितरणस्य अभियाने भारतं तीव्रगत्या अग्रे वर्धते। अभियानस्य अन्तर्गतं देशे अधुना यावत् 99,53,53,53 कोटितः अधिकानि कोविड सूच्यौषधानि वितरितानि सन्ति। भारत बायोटेक इत्यनेन समवायेन विकसितं नासिकया स्वीकरणीयं सूच्यौषधं द्वितीये तृतीये चरणे च उपयोगाय अनुमतम् अस्ति। 18 तः 60 वर्ष आयुमितानां जनानां सूच्यौषधेः प्रथमचरणस्य परीक्षणं सञ्जातम्। तालिबानेन देशस्य बहुषु भूभागेषु आधिपत्यं कृतम्। अफगानिस्तानस्य स्थितिः इतः अपि दुष्करा जायते। अपि च क्रीडासु लॉर्ड्स क्रीडाङ्गणे क्रिकेट निकष स्पर्धायाः द्वितीये दिने इंग्लैंड देशेन त्रयाणां क्रीडकानां हानौ 19-100 धावनाङ्काः अर्जिताः। भारतेन प्रथमपाल्यां 64,300 धावनाङ्काः अर्जिताः। अभिवादये, अहमस्मि सुनीलः जोशी। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः। राष्ट्रपतिः रामनाथ कोविन्दः 75तमस्य स्वतन्त्रता दिवसस्य पूर्वसन्ध्यायाम् अद्य राष्ट्रस्य सम्बोधनं करिष्यति। अस्य सम्बोधनस्य प्रसारणं दूरदर्शनस्य सर्वासु वाहिनीषु हिन्दीभाषायां सायं 7 करिष्यते। सः एव आकाशवाण्याः सर्वेषु राष्ट्रियसञ्जालेषु अपि राष्ट्रपतेः राष्ट्रस्य नाम्नि सम्बोधनं श्रोतुं शक्ष्यते। हिंदी प्रसारणस्य पश्चात् आङ्ग्लभाषायाम् अपि अस्य प्रसारणं भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी स्वतन्त्रता दिवसस्य अवसरे श्वः रक्तदुर्गस्य प्राचीरे राष्ट्रध्वज उत्तोलनं करिष्यति। राष्ट्रस्य नाम्नि सम्बोधनम् अपि प्रदास्यति। शुक्रवासरे विगते देशस्य वाहन स्क्रैप इति नीतिः आरब्धा। सा नीतिः भारतस्य विकासयात्रायाम् एकः महत्वपूर्णः पादक्षेपः सिद्धः भविष्यति। वाहन स्क्रैपिंग इति अवसंरचनायाः स्थापनार्थं गुजरात राज्ये आयोजिते निवेशक सम्मेलने प्रधानमन्त्री नरेन्द्र मोदी देशस्य जनान् निवेशकान् च अस्याः नीत्याः विषये विस्तारपूर्वकं सूचनां दत्तवान्। प्रधानमन्त्री उक्तवान् यत् एषा नीतिः देशस्य कृते अतीव महत्वपूर्णः अस्ति। सः एव नूतनसम्भावनानां प्रवर्तिका अपि एषा नीतिः भविष्यति। अपि च मोदिना उक्तं यत् स्वतन्त्रता दिवसतः पूर्वम् आत्मनिर्भर भारतस्य बृहत् लक्ष्यं प्राप्तुम् अपि एषा नीतिः महत्वपूर्णा भविष्यति। ये पॉलिसी नए भारत की मोबिलिटी को, ऑटो सेक्टर को नई पहचान देने वाली है। देश में व्हीकल पॉपुलेशन के मॉडर्नाइजेशन को, अनफिट व्हीकल्स को एक साइंटिफिक मैनर में सड़कों से हटाने में ये पॉलिसी बहुत बड़ी भूमिका निभाएगी। देश के करीब करीब हर नागरिक, हर इंडस्ट्री, हर क्षेत्र पर इससे सकारात्मक परिवर्तन आएगा। पद्म विभूषण सम्मानितस्य बाबा साहेब
पुरन्दरे इति एतस्य जन्मशताब्द्याः अवसरे आयोजिते एकं कार्यक्रमं सम्बोधयन् प्रधानमन्त्री श्री नरेन्द्र मोदी तस्मै स्वस्थ जीवनार्थं शुभकामनाः दत्तवान्। प्रधानमन्त्री मोदी एतस्मिन् अवसरे इतः अग्रे अपि तस्य मार्गदर्शनस्य आशीर्वादस्य च कृते अपि मङ्गलकामना कृतवान्। बाबा साहब पुरंदरे का जीवन हमारे मनुष्यों की इस श्रेष्ठ भावना को साक्षात चरितार्थ करता है। अपनी तपस्या से जब कोई जीवन में ऐसे योग सिद्ध करता है तो कई संयोग भी स्वयं सिद्ध होने लगते हैं। ये सुखद संयोग ही है कि जब बाबा साहब जीवन के 100वें वर्ष में प्रवेश कर रहे हैं तब साथ में ही हमारा देश भी आजादी के 75वें वर्ष में प्रवेश कर रहा है। मुझे लगता है कि बाबा साहब स्वयं भी अनुभव कर रहे होंगे कि ये संयोग उनके लिए उनकी तपस्या से प्रसन्न मां भारती का प्रत्यक्ष आशीर्वाद ही है। प्रधानमंत्री उक्तवान् यत् अनया वार्तया सर्वे परिचिताः सन्ति यत् स्वतन्त्रतायाः अमृतमहोत्सवे देशेन स्वाधीनता सेनानीनाम् अमरात्मनां च इतिहासलेखनस्य अभियानम् आरब्धमस्ति। बाबा साहेब पुरन्दरे एतत् एव पुण्यकार्यं दशकेभ्यः कुर्वन्नस्ति। प्रधानमंत्री उक्तवान् यत् एतेन शिवाजी महाराजस्य जीवनकथां तस्य इतिहाससमं च जनजने प्रापयितुं यत् योगदानं दत्तं तस्य कृते वयं सर्वे तस्य आधमर्ण्यं सदा धारयिष्यामः। प्रधानमंत्री उक्तवान् यत् छत्रपति शिवाजी महाराजं विना भारतस्य स्वरूपस्य भारतस्य गौरवस्य च कल्पना अपि कठिनास्ति। आजादी के अमृत महोत्सव में देश ने स्वाधीनता सेनानियों के अमर आत्माओं के इतिहास लेखन का अभियान शुरू किया है। बाबा साहब पुरंदरे यही पुण्य कार्य दशकों से करते आ रहे हैं। अपना पूरा जीवन इसी एक मिशन के लिए उन्होंने खपा दिया है। उन्होंने शिवाजी महाराज के जीवन को, उनके इतिहास को जन जन तक पहुंचाने में जो योगदान दिया है उसके लिए हम सभी उनके हमेशा ऋणी रहेंगे। मुझे खुशी है कि हमें उनके इस योगदान के बदले देश को उनके प्रति कृतज्ञता ज्ञापित करने का सौभाग्य मिला है। केंद्रीय खेल मंत्री अनुराग सिंह ठाकुरः फिट इंडिया फ्रीडम रन इति राष्ट्रव्यापी कार्यक्रमं ह्यः आरब्धवान्। युवक कार्यक्रम खेल मंत्रालय द्वारा स्वतंत्रतायाः अमृत महोत्सवस्य अंतर्गतं समस्ते देशे फिट इंडिया फ्रीडम रन इत्यस्य द्वितीय चरणस्य आयोजनं भवति। राजधान्याः दिल्ल्याः ध्यानचंद राष्ट्रीय क्रीडाङ्गणस्य प्राङ्गणे आयोजिते एतस्मिन् धावने केंद्रीय खेल मंत्रिणम् अतिरिच्य खेल राज्यमंत्री निशीथ प्रमाणिक सहिताः अन्ये अपि गणमान्याः उपस्थिताः आसन्। अद्य आयोजिते ध्यानचंद्र स्टेडियम तः अकबर रोड पर्यन्तं द्विचक्रिका यात्रा कार्यक्रमे खेलमंत्री अनुराग ठाकुरः, केंद्रीय विधिमंत्री किरेन रिजिजू, केंद्रीय स्वास्थ्य मंत्री मनसुख मंडाविया च उपस्थिताः आसन्। भारतस्य स्वाधीनतायाः 75तमीं वर्षपूर्तिम् उपलक्ष्य स्वाधीनतायाः अमृत महोत्सव रूपे सशस्त्रबलैः रक्षा मन्त्रालयस्य विभिन्न संघटनैः च समस्ते अपि देशे विभिन्नाः कार्यक्रमाः आयोजिताः। रक्षामंत्री राजनाथ सिंह ह्यः एतेषां कार्यक्रमाणाम् औपचारिकं शुभारम्भं कृतवान्। स्वाधीनतायाः अमृत महोत्सवं प्रसार भारती समवायः अपि जनसहभागितायाः उत्तम भावनापूर्वकं मानयिष्यति। दूरदर्शनस्य आकाशवाण्याश्च सर्वासु वाहिनीषु सञ्जालेषु च पूर्णदिवसपर्यन्तं स्वतन्त्रता दिवसस्य विशेषप्रसारणं भविष्यति। डीडी न्यूज़ वाहिन्यां क्षेत्रशः विशिष्टकार्यक्रमाणां प्रसारणम् अपि भविष्यति।
सः एव त्रिदिवसीय चलच्चित्रमहोत्सवस्य अन्तर्गतं सर्वश्रेष्ठ भारतीय देशभक्तिपूर्णानां चलच्चित्राणां प्रदर्शनं करिष्यते। हिमाचलप्रदेशे किन्नौर क्षेत्रस्य पश्चात् लाहौल स्पीति मध्ये भूस्खलनेन विनाशलीला दर्शिता। प्रशासनेन सूचनायाः प्राप्तेः पश्चात् एव नालदा ग्रामः सुरक्षादृष्ट्या रिक्तः कृतः अस्ति। अथ च नदीतटे स्थिताः ग्रामाः अपि रिक्तीकर्तुं निर्देशाः दत्ताः। रक्षोद्धारकार्यार्थं राष्ट्रीय आपदामोचनबलस्य भटाः नियोजिताः सन्ति। कोरोना संक्रमणं विरुध्य सूच्यौषधवितरणस्य अभियाने भारतं तीव्रगत्या अग्रे वर्धते। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अनुसारेण राष्ट्रव्यापी सूच्यौषधवितरणस्य अभियानस्य अन्तर्गतं देशे अधुना यावत् 99,000,000 350 लक्षाधिक 350 कोटिसहस्रतः अधिकानि कोविड सूच्यौषधानि वितरितानि सन्ति। सूच्यौषध वितरण अभियानस्य अन्तर्गतं 18 तः 44 वर्ष आयुयुतस्य समूहस्य जनेभ्यः अधुना यावत् 56 लक्षाधिक 20 कोटितः अधिकानि सूच्यौषधानि वितरितानि सन्ति। सूच्यौषध वितरण अभियानस्य 10-200तमे दिने सायं 7 वादने यावत् 56 लक्षतः अधिकानि कोविड सूच्यौषधानि वितरितानि सन्ति। अफगानिस्तानस्य स्थितिः इतः अपि दुष्करा जायते। तालिबानेन देशस्य बहुषु भूभागेषु आधिपत्यं कृतं। देशस्य प्रमुखप्रान्तः कान्धारः अपि अधुना तालिबानेन निजनियन्त्रणे कृतं। नागरिकाणां सुरक्षायै अमेरिका ब्रिटेन देशौ सैन्यभटान् प्रेषयिष्यतः। संयुक्तराष्ट्रमञ्चेन प्रतिवेशिदेशाः उक्ताः यत् ते शरणार्थिनां कृते सीमपिधानं न कुर्युः। लॉर्ड्स क्रीडाङ्गणे क्रिकेट निकषस्पर्धायाः द्वितीये दिने इंग्लैंड दलेन त्रयाणां क्रीडकानां हानौ 19-100 धावनाङ्काः अर्जिताः। भारतेन प्रथमपाल्यां 64,300 धावनाङ्काः अर्जिताः। प्रियाः दर्शकाः, वार्तावली इति साप्ताहिक्याः संस्कृतपत्रिकायाः 300तमस्य संस्करणस्य प्रसारणम् अद्य सायं 6 वादने भविष्यति। इदं संस्करणं स्वतन्त्रतायाः 75तम्याः वर्षग्रन्थेः पूर्वसन्ध्यायां प्रसारयिष्यते। विस्तारयन् भुवि यशो निधनं प्रयाति। आंग्लाः अजाः सन्ति। अजाः माने छाद्यः और तम ताः अजाः अत्ति खादति इति आजादा। तो यह आंग्ल शासकान् अजारूपान् खादति अर्थात तेषां नाशं करोति सः आजादा। तो चंद्रशेखर आजादः तत्र आसीत्। हमने सुना था एक है भारत, सब मुल्कों से नेक है भारत। वार्ता संस्करणम् एतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् भूयात् मङ्गलम्।